प्रातः स्मरणम्। कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनं समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानुः भूमिसुतो बुधश्च गुरुश्च शुक्रस्य निराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातं। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरिपिङ्गलौ च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातं। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। पृथ्वी सगन्धा सरसास्तदापः स्पर्शी स्वर्शी च वायुर्ज्वलनं च तेजः नभः शब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातं। प्रातस्मरणमेतद्यो विदित्वा दरदः पठेत् स सम्यक् धर्मनिष्ठः स्यात् संस्कृताखण्डभारत। भारत माता की जय।